अनादि में अनंत में इस किताब का पेज नंबर 789 सूर्योपनिषत्। ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सूर्य आत्मा जगतस्तस्तुषश्च सूर्याद्वै खल्विमानि भूतानि जायन्ते सूर्याद्यज्ञः पर्जन्यो नमात्मा। नमस्ते आदित्य त्वमेव प्रत्यक्षं कर्म कर्तासि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं विष्णुरसि त्वमेव प्रत्यक्षं रुद्रोसि त्वमेव प्रत्यक्षं मृगसि त्वमेव प्रत्यक्षं यजुरसि त्वमेव प्रत्यक्षं सामासि त्वमेव प्रत्यक्षमथर्वासि त्वमेव सर्वं छन्दोसि। आदित्याद्वायुर्जायते आदित्याद्भूमिर्जायते आदित्यादापो जायन्ते आदित्याज्योतिर्जायते आदित्याद्व्योमदिशो जायन्ते आदित्याद्देवा जायन्ते आदित्याद्वेदा जायन्ते। आदित्यो वा एष एतन्मण्डलन्तपति असावादित्यो ब्रह्मा। आदित्योऽन्तःकरणमनोबुद्धिचित्ताहङ्काराः आदित्यो वैव्यानः समानो दानोपानः प्राणः। आदित्यो वै श्रोत्रत्वक्चक्षूरसनग्राणाः। आदित्यो वै वाक्पाणिपादपायूपस्थाः। आदित्यो वै शब्दस्पर्शरूपरसगन्धाः। आदित्यो वै वचनादानागमनविसर्गानन्दाः। आनन्दमयो विज्ञानमयो विज्ञानगण आदित्यः। नमो मित्राय भानवे मृत्योर्मा पाहि भ्राजिष्णवे विश्वहेतवे नमः। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च। ओम शांति शांति शांति। मुंडकोपनिषत् दिव्यो ह्यमूर्तः पुरुषः स बाह्याभ्यंतरो यजः अप्राणो ह्यमनाः शुभ्रो यक्षरात् परतः परः। हिरण्मये परे कोशे विरजं ब्रह्म निष्कलं तच्छुभ्रं ज्योतिषां ज्योतिस्तद्यदा आत्मविदो विदुः। न तत्र सूर्यो भाति न चन्द्रतारकं नेमा विद्युतो भान्ति कुतोऽयमग्निः। तमेव भान्तमनुभाति सर्वं तस्य भासा सर्वमिदं विभाति। ब्रह्मैवेदममृतं पुरस्ताद्ब्रह्म पश्चाद्ब्रह्म दक्षिणतश्चोत्तरेण अधश्चोर्ध्वं च प्रसृतं ब्रह्मैवेदं विश्वमिदं वरिष्ठम्। बृहच्च तद्दिव्यमचिन्त्यरूपं सूक्ष्माच्च तत्सूक्ष्मतरं विभाति। दूरात् सुदूरे तदिहान्तिके च पश्यत्स्विहैव निहितं गुहायां। न चक्षुषा गृह्यते नापि वाचा नान्यैर्देवैस्तपसा कर्मणा वा। ज्ञानप्रसादेन विशुद्धसत्त्वस्ततस्तु तं पश्यते निष्कलं ध्यायमानः। कैवल्योपनिषत् यत्परं ब्रह्म सर्वात्मा विश्वस्यायतनं महत् सूक्ष्मात् सूक्ष्मतरं नित्यं तत्त्वमेव त्वमेव तत्। जाग्रत्स्वप्नसुषुप्त्यादि प्रपञ्चं यत्प्रकाशते तद्ब्रह्माहमिति ज्ञात्वा सर्वबन्धैः प्रमुच्यते। त्रिषु धामसु यद्भोग्यं भोक्ता भोगश्च यद्भवेत् तेभ्यो विलक्षणः साक्षी चिन्मात्रोऽहं सदाशिवः। मय्येव सकलं जातं मयि सर्वं प्रतिष्ठितं मयि सर्वं लयं याति तद्ब्रह्माद्वयमस्म्यहम्। अणोरणीयानहमेव तद्वत् महानहं विश्वमहं विचित्रं पुरातनोऽहं पुरुषोऽहमीशः हिरण्मयोऽहं शिवरूपमस्मि। अपाणिपादोऽहमचिन्त्यशक्तिः पश्याम्य चक्षुः सशृणोम्य कर्णः।
अहम विजानामि विविक्त रूपः न चास्ति वेत्ता मम चित् सदाहम्। छांदोग्योपनिषत् सामवेद का महावाक्य। स य एषोऽणिमय तदात्म्यमिदगं सर्वं तत्सत्यं स आत्मा तत्त्वमसि श्वेतकेतो इति।